आत्मसात्गुरु भक्त्या यदक्ति यथा विधि आराधनन्त वै वेदं गृहाण पुरुषोत्तम ज्ञानतो वापि यथोक्तं कामानेवावरुन्धे यज्ञ भगवान् को राजराष्ट्राभिवृद्ध्यर्थं पुरुषमन्त्रेण हुत्वा सम्पादाख्यं स्वीकृत्य महाकुम्भे सेचयेत् स्वाहा शुचं जलेन सम्पूर्य वर्मणा परिशिच्य ओम कवचाय हुं परिशेकावशिष्टवारिणा आत्मानं प्रोक्षयेत् नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नमः आखमनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः सिंहचक्रधरं देवं किरीटादिविभूषितं ज्ञानतो वापि यथोक्तं न कृतं मया तत्सर्वं हसिसूव्रत मन्त्रहानिः क्रियाः निस्खलनादित यद्भवेत् तत्सर्वं पूर्णमेवास्तु क्षन्तमर्हसि सुव्रत अज्ञानादर्थलोभात् वा रागद्वेषात् प्रमादतः अपराधकृतो यस्त्वं क्षमस्व पुरुषोत्तम मया वा मज्जनैर्वापि मम बन्धुभिरेव वा अपराधशतं यस्तत्क्षमस्व पुरुषोत्तम असत्यं विधिवद्गर्भं ब्रह्माद्यैरपि पूजनं न्यूनातिरिक्तौ व्याघातं तत्क्षमस्व जगत्पते उपचारापदेशेन कृतान् हरहर्मया अपचाराणि मान् सर्वान् क्षमस्व पुरुषोत्तम भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि विप्रतिपन्नानां त्वमेव शरणं विभो सर्वं श्रीकृष्णं कल्याणनिधयेऽर्थिनाम् श्रीनिवासाय मङ्गलम् मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनोजाय सार्वभौमाय मङ्गलम् मङ्गलाशासनमलैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् ॐ तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरातदम् तद्विप्रासो विपन्यवो जागृवान् सस्समिन्धते विष्णोर्परमं पदं पर्याप्यानन्दराय सर्वस्तोमोतिरात्रवुत्तममहर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् वानराय विद्महे लीलाय धीमहि प्रचोदयात् देवस्य देव्यो अनन्तभोगोऽस्तु देव्योः अनन्तानन्दभोगोऽस्तु स्वामिनः स्वस्य मन्त्रार्थाः सत्याः सफलाः सन्ति भवन्तो महान्तो न गृह्णन्तु चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु सर्वेषां ब्राह्मणादीनां चातुर्वर्ण्यानां च व्याधिचोरदुर्भिक्ष अनावृष्टिराजबाधादि सर्वोपद्रवशान्तिरस्तु श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जय श्रीमन्नारायण जय श्रीमन्नारायण जय श्रीमन्